इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागुं सुरे। ओं गंगणपतये नमः। ओं गुरुभ्यो नमः। अथ आचमनम्। अथ गणपतिवंदनम्। ओं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथ प्राणायामम्। ओमापो ज्योतिरसोमृतं ब्रह्म भूर्भुवः सुवरो। अथ गुरुप्रार्थना। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां श्रीदक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अथ आसनभो पूजा भूमि प्रार्थना च। अस्य श्री आसन महामन्त्रस्य पृथिव्यामेरुपृष्ठ ऋषिः सुतलं छन्दः कूर्मो देवता आसने विनियोगः। पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारयमां देवि पवित्रं कुरु चासनम्। महीद्यौः पृथिवी च न इमै यज्ञं विमिक्षताम् पिप्रता नो भरेमभिः। अथ संकल्पम्। होल्ड संकल्प मुद्रा। ममोपात्त समस्त दुरित क्षय द्वारा श्री परमेश्वर प्रीत्यर्थम शुभे शोभने मुहूर्ते आद्य ब्रह्मणः द्वितीय परार्धे श्वेतवराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बोद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे भारतदेशे ऋषिकेश नगरे विश्वशक्ति दिनोत्सवस्य निमित्तेन ऋषिकेशे भारतदेशे पवित्र गंगा तटे संपन्ने अतिरुद्र शतचंडी महायज्ञेऽङ्गभूतत्वेन शकाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादीनां षष्ट्याः संवत्सराणां मध्ये पराभवनाम संवत्सरे उत्तरायणे वसंत ऋतौ मीनमासे चैत्रचान्द्रमासे कृष्णपक्षे एकादशम्यां शुभतिथौ इंदुवासरयुक्तायां श्रविष्ठा नक्षत्रयुक्तायां शुभयोगयुक्तायां भवकर्णयुक्तायां ममोपात समस्त दुरित क्षय द्वारा श्री परमेश्वर प्रीत्यर्थम धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम इष्टकाम्यार्थ सिद्ध्यर्थम सर्वकार्य आनुकूल्य सिद्ध्यर्थम सर्वमंगलावाप्त्यर्थम महदैश्वर्य अवाप्त्यर्थम देशकाल पात्र अनुसारयैः यथा संभव द्रव्यैः यथाशक्तिः मम श्री सांब परमेश्वर प्रीत्यर्थम रुद्रहोमं कर्म करिष्ये तेन परमेश्वरं प्रीणयामि उपस्पृश्य। अथ होमकुंड स्थापनम यत्राग्निः स्थापयते तत्र श्वेत तण्डुलचूर्णेन प्रादेशमात्रं स्थण्डिलं चतुरश्रमण्डलं कल्पयित्वा होमकुंडं सदा भूमौ स्थापनीयं। स्थण्डिलोपरि प्राचीः उदीचीश्च तिस्रस्तिस्रो रेखा लिखित्वा अद्भिरवोक्ष्य शकलं नैऋत्यां निरस्य अप उपस्पृश्य
अथ अग्निप्रतिष्ठापनम् ॐ भूर्भुवः सुवरोम् इति अग्निं प्रतिष्ठाप्य अग्निधारण पात्रे अक्षतानद्भिश्च सेचयित्वा राज्यस्थालीं प्रोक्षणी पात्रं प्रणिता पात्रम् इतरदर्भिर्मञ्च अथ पवित्रं समावप्रच्छिन्नाग्रौ द्वौ दर्भौ प्रादेशमात्रौ पवित्रे कृत्वा उपस्पृश्य अद्भिरनुव्रज्य स पवित्रे पाणिना पात्राणि संवृश्य प्रोक्षणी पात्रम् आदाय पश्चिम परिस्तरणात् बहिर्दर्भेषु निधाय स पवित्रे प्रोक्षणी पात्रे अक्षतैः सह आसिच्य हस्तयोः अंगुष्ठोपकनिष्ठकाभ्याम् उदगग्राभ्यां पवित्राभ्यां प्राची स्त्रिः उत्पूय ओम ह्रीं हौं नमः शिवाय ओम ह्रीं हौं नमः शिवाय ओम ह्रीं हौं नमः शिवाय पात्राण्युत्तानानि कृत्वा इद्मग्रन्थिं विस्रस्य स पवित्रे पाणिना सर्वाभिरद्भिः त्रिः प्रोक्ष्य प्रणिता पात्रे पवित्रन्निधाय प्रोक्षणी पात्रं दक्षिणतो निधाय प्रणिता पात्रम् आदाय पवित्रे तस्मिन् निधाय पूर्ववत् अक्षतैः सह आसिच्य पूर्ववत् प्राची स्त्रिः उत्पूय ओम ह्रीं हौं नमः शिवाय ओम ह्रीं हौं नमः शिवाय ओम ह्रीं हौं नमः शिवाय समं प्राणैर्हृत्वा उत्तरेणाग्निं दर्भेषु साधयित्वा पवित्रम् आज्यपात्रे निधाय दर्भैः प्रच्छाद्य Have some akshatas in hand to invoke Varuna. ओम भूर्भुवः सुवरोम् ओम वं तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्युरुषगुं समान आयुः प्रमोषीः ओम वरुणाय नमः सकलाराधनैः स्वच्चितम् अथ ब्रह्मा आवाहनम् अग्नेः दक्षिणतो ब्रह्माणं दर्भेषु निषाद्य अस्मिन् रुद्रहोमकर्मणि ब्रह्माणं त्वां भवन्तं वृणे ओम ब्रह्मणे नमः सकलाराधनैः स्वच्चितम् आज्यपात्रम् आदाय अम्मा
अपरेणाग्निं पवित्रां तर्हितायामाज्यस्थाल्यामाज्यं निरूप्य उदीचोऽङ्गारान् निरोह्य तेष्वाज्यमधिश्रित्य ज्वलता तृणेनावद्योत्य द्वे दर्भाग्रे प्रच्छिद्य प्रक्षाल्य प्रत्यस्य त्रिः पर्यग्निकृत्वा उदगोद्वास्य अंगारान् प्रत्योह्य आज्यस्थालीं स्वपुरतो निधाय उदगग्राभ्यां पवित्राभ्यां पुनराहारं त्रिः उत्पूय ओम ह्रीं हौं नमः शिवाय ओम ह्रीं हौं नमः शिवाय ओम ह्रीं हौं नमः शिवाय पवित्र ग्रंथिं विस्रस्य अप उपस्पृश्य प्रागग्रमग्नौ प्रहरति अथ दर्वी संस्कारम् अथ दर्व्यौ तदग्नौ प्रतितप्य दर्भैः संमृज्य मूनु पुनः प्रतितप्य प्रोक्ष्य निधाय दर्भान् अद्भिः संस्पृश्य अग्नौ प्रहरति परिधीन् परिदधाति स्थविष्ठो मध्यमः अणीयान्द्राघीयान् दक्षिणार्घ्यः अनिष्ठो हृसिष्ठ उत्तरार्घ्यः मध्यमं परिधिमुपस्पृश्य आघानसमिधौ ऊर्ध्वाग्रं दक्षिण उत्तरश्चाभिदधाति अथाग्निं परिषिञ्चति परफॉर्म परिषेचनम अदितेनुमन्यस्व अनुमतेनुमन्यस्व सरस्वतेनुमन्यस्व देवसवितः प्रसुव अथ अग्निध्यानम् अग्नेः ध्यानं कुर्यात् चत्वारि शृङ्गात्रयो अस्य पादाद्वे शीर्षे सप्तहस्तासो अस्य
त्रिधा बद्धो वृध वृषभोरोरवीति महोदेवो मर्त्यागुम् आविवेश एष हि देव प्रदिशो नु सर्वाः पूर्वो हि जातः स उगर्भे अन्तः स विजायमानः स जनिष्यमाणः प्रत्यङ्मुखास्तिष्ठति विश्वतो मुखः प्राङ्मुखो देवहे अग्ने अभिमुखो भव अथ अग्न्यलङ्करणम् इंद्राय नमः अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायवे नमः सोमाय नमः ईशानाय नमः अग्नये नमः आत्मने नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः इद्मम् आदाय द्विः अभिघार्य मूलमध्ययोः मध्यं मृगीमुद्रया गृहीत्वा अस्मिन् रुद्रहोम कर्मणि ब्रह्मन् इद्ममाधास्ये ओमाधत्स्व इति ब्रह्मणोक्ते इद्ममाधाय अथ पूर्वांग आज्य होमम्. Please have your left hand touching the ajyapatram. इतर दर्व्या आज्यमादाय प्रजापतिं मनसा ध्यायन् वायव्यादि आग्नेयान्तं प्रजापतय इदन्न मम प्रधान दर्व्या आज्यं गृहीत्वा नैऋत्यादि ईशानान्तं स्वाहा इंद्राय इदन्न मम अथ आज्य भागो जुहोति उत्तरार्धपूर्वार्धे अग्नये स्वाहा अग्नय इदन्न मम दक्षिणार्धपूर्वार्धे सोमाय स्वाहा सोमाय इदन्न मम मध्ये अग्नये स्वाहा अग्नय इदन्न मम संकल्प आरंभ प्रभृति एतत्क्षण पर्यन्तं मध्ये संभावित समस्त दोष प्रागश्चित्तार्थं सर्व प्रागश्चित्तं होष्यामि. ओम भूर्भुवः सुवः स्वाहा प्रजापतय इदन्न मम. अथ प्रधान होमम्. The Chaturgrahitam process is the same as we did yesterday. असौ यस्ताम्रो अरुण उत बभ्रुस्सु मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहो. असौ यस्ताम्रो अरुण उत बभ्रुस्सु मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे. स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम. असौ यस्ताम्रो अरुण उत बभ्रुस्सु मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहो. असौ यस्ताम्रो अरुण उत बभ्रुस्सु मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे. स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम. असौ यस्ताम्रो अरुण उत बभ्रुस्सु मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहो. असौ यस्ताम्रो अरुण उत बभ्रुस्सु मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे. स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम. असौ यस्ताम्रो
अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहो असव्यस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहो असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहो असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहो असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहो असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहो असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहो असौयस्ताम्रो अरुण उत बभ्रुस्व मंगलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम Please offer ghee, the Pradhana Homakarta, please offer ghee to the Havis, to the Havan Samagiri bowls. We'll be starting in 5 seconds. ओं नमो भगवते रुद्राय ओं नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम यातेषु शिवतमा शिवं बभूवते धनुः शिवाचरव्यायातवतया नो रुद्रमृडय स्वाहा आदित्यात्मक श्रीरुद्राय इदन्न मम याते रुद्र शिवा तनूरघोरा पापकाशिनी तगानस्तनुवाश
गिरिशन्तमया गिरिशन्ताभिचाकशीः स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसे पुरुषं जगत् स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीगश्च सर्वाञ्जम्भयं सर्वाश्च गातु धान्यः स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम असौयस्ताम्रो अरुण उत बभ्रुस्व मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रशो वैशागुं हेड ईमहे स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि स दृष्टो मृडगातिनः स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम नमो अस्तु नीलग्रीवागसहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम प्रमुञ्च धन्वनस्त्वमुभयोरात्नियोर्ज्यां याश्च ते हस्त इषवः पराता भगवो वपः स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम अवतत्य धनुस्त्वगुं सहस्राक्षशतेषु धे निचीर्य शल्यानां मुखा शिवो नः सुमना भव स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम विद्यन्धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गथे स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम नमस्ते अस्त्वायुधायानातताय धृष्टवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहि तग् स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमस्तस्पिञ्जराय विषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहितागस्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दगते पत्तीनां पतये नमो नमः कृत्स्नवीतागधावते सत्त्वनां पतये नमः स्वाहा आदित्यात्मक श्रीरुद्राय इदं न मम नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमस्त्रिकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तं चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णेषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आगच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च गानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नम
नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो घृत्सेभ्यो घृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहेतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयोभ्यश्वनेभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः नमो भवाग च रुद्राग च नमः शर्वाग च पशुपतये च नमो नीलग्रीवाग च शितिकण्ठाग च नमः कपर्दिने च व्युक्तकेशाग च नमः सहस्राक्षाग च शतधन्वने च नमो च शिपिविष्टाग च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाग च वामनाग च नमो बृहते च वर्षीयसे च नमो वृद्धाग च संवृध्वने च नमो अग्र्याग च प्रथमाग च नम आशवे च जिनाग च नमः शीघ्र्याग च शेभ्याग च नम ऊर्म्याग च वस्वन्द्याग च नमः स्रोतस्याग च द्वीप्याग च स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः नमो ज्येष्ठाग च कनिष्ठाग च नमः पूर्वजाग च परजाग च नमो मध्यमाग च पगल्भाग च नमो जघन्याग च बुद्ध्याग च नमः सोऽभ्याग च प्रतिसर्व्याग च नमो गाम्याग च क्षेम्याग च नमः उर्वर्याग च खल्याग च नमः श्लोक्याग च वसायाग च नमो वन्याग च कक्ष्याग च नमः श्रवाग च प्रतिश्रवाग च नमः आशुषेणाग चाशुरथाग च नमः शूराग च विन्दते च नमो वर्मिणे च वरोथिने च नमो बिल्मिने च कवचिने च नमः श्रुताग च श्रुतसेनाग च स्वाहा आदित्यात्मक श्रीरुद्राग इदं नमः नमो दुन्दुभ्याग च हनन्याग च नमो धृष्णवे च प्रमृषाग च नमो दूताग च प्रहिताग च नमो निषङ्गिणे चेषुधिमते च नमः तीक्ष्णेशवे च युधिने च नमः स्वायुधाग च सुधन्वने च नमः श्रुत्याग च पथ्याग च नमः काट्याग च नीप्याग च नमः सोत्याग च सरस्याग च नमो नात्याग च वैशन्ताग च नमः कोप्याग च भट्याग च नमो वर्ष्याग च वर्ष्याग च नमो मेघ्याग च विद्युत्याग च नम ईध्र्याग च तप्याग च नमो वात्याग च रेष्म्याग च नमो वास्तव्याग च वास्तुपाग च स्वाहा आदित्यात्मक श्रीरुद्राग इदं नमः नमः सोमाग च रुद्राग च नमस्ताम्राग च अरुणाग च नमः शङ्गाग च पशुपतये च नम उग्राग च भीमाग च नमो अग्रे वधाग च दूरे वधाग च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराग नमः शम्भवे च मयो भवे च नमः शङ्कराग च मयस्कराग च नमः शिवाग च शिवतराग च नमस्तेथ्याग च कोल्याग च नमः पार्याग च वार्याग च नमः प्रतरणाग चोत्तरणाग च नमः आतार्याग च लाप्याग च नमः षष्प्याग च फेन्याग च नमः सिकत्याग च प्रवाक्याग च स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः नम इरण्याग च प्रपथ्याग च नमः किगुंशिलाग च क्षगणाग च नमः कपर्दिने च पुलस्तगे च नमो गोष्ठ्याग च गृह्याग च नमस्तल्प्याग च गेह्याग च नमः काट्याग च गह्वरेष्ठाग च नमो हृदयाग च निवेष्ट्याग च नमः पागुंसव्याग च रजस्याग च नमः शुष्क्याग च हरित्याग च नमो लोप्याग चोलप्याग च नमः ऊर्व्याग च सूर्व्याग च नमः पर्ण्याग च पर्णश
पद्याय च नमोपगुरमाणाय चाभिघ्नते च नम आखिदते च प्रखिदते च नमो वह्किरिकेभ्यो देवानागुं हृदकेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत्स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः याते रुद्र शिवा तनो शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे तगानो मृडजीवसे स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरग् स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः मृडानो रुद्रो तनो मगस्कृधिक्षगद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरागजे पिता तदश्याम तव रुद्रप्रणीतौ स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधे पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीर्षः स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीर्षः वीरान्मानो रुद्रभावितो वधीर् हविष्मन्तो नमसा विधेमते स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तो रक्षा च नो अधि च देवब्रोक्यधा च नः शर्प गच्छद्विबर्हा स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः स्तुहि श्रुतं कर्तसदं युवानं मृगन्न भीममुपहत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेना स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमेढ्वस्तोकागतनयाय मृडगः स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः मेढुष्टमशिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्यं वसान आचर पिनाकं बिभ्रदाकहि स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः विकिरीट विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधिः स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः सहस्राणि सहस्रशोगे रुद्रा अधिभूम्या तेषाकुं सहस्रयोजने वधन्वानि तन्वसि स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः अस्मिन् महत्यर्णवे अन्तरिक्षे भव अधि तेषाकुं सहस्रयोजने वधन्वानि तन्वसि स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः नीलग्रीवाश्चितिकण्ठाः शर्वा अधः क्षमाचराः तेषाकुं सहस्रयोजने वधन्वानि तन्वसि स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः नीलग्रीवाश्चितिकण्ठादिवकुं रुद्रा उपश्रिताः तेषाकुं सहस्रयोजने वधन्वानि तन्वसि स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः तेषाकुं सहस्रयोजने वधन्वानि तन्वसि स्वाहा आदित्यात्मक श्रीरुद्राय इदं नमः
ये भूतानामधिपतयो विशिखासः कपर्दिनः तेषाकुं सहस्रयो जने वधन्वानि तन्मसि स्वाहा आदित्यात्मकः श्रीरुद्राग इदन्न मम ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषाकुं सहस्रयो जने वधन्वानि तन्मसि स्वाहा आदित्यात्मकः श्रीरुद्राग इदन्न मम ये पथां पथिरक्षक ऐलभृदायव्युधः तेषाकुं सहस्रयो जने वधन्वानि तन्मसि स्वाहा आदित्यात्मकः श्रीरुद्राग इदन्न मम ये तीर्थानि प्रचरन्ति श्रिकावन्तो निषङ्गिणः तेषाकुं सहस्रयो जने वधन्वानि तन्मसि स्वाहा आदित्यात्मकः श्रीरुद्राग इदन्न मम य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषाकुं सहस्रयो जने वधन्वानि तन्मसि स्वाहा आदित्यात्मकः श्रीरुद्राग इदन्न मम नमो रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृळगन्तु ते गन्ध्विष्मो यश्च नो वेष्टितं वोजं भेदधामि स्वाहा पृथिवीषद्भ्यो रुद्रेभ्य इदन्न मम नमो रुद्रेभ्यो ये अन्तरिक्षे येषां वात इषवष्टेभ्यो न दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृळगन्तु ते गन्ध्विष्मो यश्च नो द्वेष्टितं वोजं भेदधामि स्वाहा अन्तरिक्षसद्भ्यो रुद्रेभ्य इदन्न मम नमो रुद्रेभ्यो ये दिव्येषां वर्षमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडगन्तु ते गन्ध्विष्मो यश्च नो द्वेष्टितं वोजं भेदधामि स्वाहा दिविषद्भ्यो रुद्रेभ्य इदन्न मम Namaskaram. Now we'll commence Chamaka Homam. At the end, in the 11th Anuvakam, at the end, those who are offering Havan Samagri, whatever is remaining, you should offer at the end, 11th, into the Homakundam. In order not to put too much at the end, try to equally distribute into 11 offerings. Okay? Are you understanding what I'm saying? Thank you very much. इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्य पागुं सुरे अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रगतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगुंषि च मे शरीराणि च मे स्वाहा ज्यैष्ठ्यं च म आधिपत्यं च मे भञ्जुश्च मे भामश्च मे मश्च मे अन्धश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे स्पृशिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे स्वाहा
शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वच्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे गन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लगश्च मे ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे शोषा च मे सुदिनञ्च मे स्वाहा ऊर्च मे सोनृता च मे पगश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्भिश्च मे सपीतिश्च मे कृषश्च मे वृष्टिश्च मे जैत्रञ्च म औद्भिद्यञ्च मे रगिश्च मे रागश्च मे पुष्टञ्च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भोग्यश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कोक्यवाश्च मे नञ्च मे क्षुच्च मे व्रेघयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्कवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे स्वाहा अश्मा च मे मृत्तिका च मे गिरगश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे गृश्च म आपश्च मे वेरुधश्च म ओषधयश्च मे कृष्टपच्यञ्च मे कृष्टपच्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे स्वाहा अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्विनौ च म इन्द्रश्च मे भरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे स्वाहा अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च म उपागुंशुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रगणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे तिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पदीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पाग्निवतश्च मे हार्योजनश्च मे स्वाहा इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे स्रुचश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्च म आधवनीयश्च म आग्नेयेध्रञ्च मे हविर्धानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे वभृतश्च मे स्वगाकारश्च मे स्वाहा अग्निश्च मे गर्भश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे यौश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्ता वृक्ष मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथं तरे च मे यज्ञेन कल्पेतागस्वाहा गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्जवान् च मे तुर्जौही च मे पष्ठवान् च मे पष्ठौही च म उक्षा च मे वशा च म ऋषभश्च मे वेहश्च मे नट्मान् च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन
यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतागश्रोत्रयज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतामात्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पतागस्वाहा एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यष्टियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च स्वाहा अग्ना विष्णुभ्याम् इदन्नमः Please get ready for Svishtakrita Homam. इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्य पागुं सुरे हव्यवाहमभिमातिशाहं रक्षोहणं पृतनासु जिष्णुं ज्योतिष्मन्तन्देद्यतं पुरन्धिम् अग्निग्स्विष्टकृतमाहुवेम स्विष्टमग्ने अभितत्प्रीणाहि विश्वादेव पृतना अभिष्य उरुण्णः पन्थां प्रदिशन् विभाहि ज्योतिष्मध्ये ह्यजरन्नायुः स्वाहा अग्नये स्विष्टकृत इदन्न मम अथ महाव्याहृति होमः प्लीज यूज इतरदर्वी ओम भूरग्नगे च पृथिव्यै च महते च स्वाहा अग्नग इदन्न मम ओम भुवो वायवे चान्तरिक्षाय च महते च स्वाहा वायव इदन्न मम ओम सुवनादित्याय च दिवे च महते च स्वाहा आदित्याय इदन्न मम ओम भूर्भुवः सुवश्चन्द्रमसे च नक्षत्रेभ्यश्च दिग्भ्यश्च महते च स्वाहा चन्द्रमसे नक्षत्रेभ्यो दिग्भ्यो महत इदन्न मम अथ जगादि होमः एतत् कर्म समृद्ध्यर्थं जगादि होमं करिष्ये चित्तं च स्वाहा चित्या इदन्न मम चित्तिश्च स्वाहा चित्या इदन्न मम आकूतं च स्वाहा आकूताय इदन्न मम आकूतिश्च स्वाहा आकूत्या इदन्न मम विज्ञातं च स्वाहा विज्ञाताय इदन्न मम विज्ञानश्च स्वाहा विज्ञानाय इदन्न मम मनश्च स्वाहा मनस इदन्न मम शक्वरीश्च स्वाहा शक्वरेभ्य इदन्न मम दर्शश्च स्वाहा दर्शाय इदन्न मम पौर्णमासश्च स्वाहा पौर्णमासाय इदन्न मम बृहच्च स्वाहा बृहत इदन्न मम रथन्तरश्च स्वाहा रथन्तराय इदन्न मम प्रजापतिर्जयानिन्द्राय वृष्णे प्रागच्छदुग्रः पृतनाज्येष्ठ तस्मै विश्वः समनमन्तः सर्वाश्च उग्रस्य हि हव्यो बभूव स्वाहा प्रजापतय इदन्न मम अग्निर्भूतानामधिपतिस्तमावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रेस्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहो न मम यमः पृथिव्योऽधिपतिस्तमावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रेस्यामाशिष्यस्यां
पुरोधायामस्मिन् कर्मण्य स्यात् देवहोत्यागस्वाहा यमाय इदन्न मम वायुरन्तरिक्षस्याधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्य स्यात् देवहोत्यागस्वाहा वायव इदन्न मम सूर्यो दिवोऽधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा सूर्याय इदन्न मम चन्द्रमा नक्षत्राणामधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा चन्द्रमस इदन्न मम बृहस्पतिर्ब्रह्मणोऽधिपतिः समाहा चन्द्रमस इदन्न मम बृहस्पतिर्ब्रह्मणोऽधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा बृहस्पतय इदन्न मम ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा वरुणाय इदन्न मम समुद्रस्रोत्यानामधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा समुद्राय इदन्न मम अन्नगुं साम्राज्यानामधिपतिः तन्मावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा अन्नाय इदन्न मम सोम ओषधीनामधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा सोमाय इदन्न मम सविता प्रसना वामधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा सवित्र इदन्न मम रुद्रः पशूनामधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा रुद्राय इदन्न मम अप उपस्पृश्य त्वष्टारूपाणामधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा त्वष्ट्र इदन्न मम विष्णुपर्वतानामधिपतिः समावत्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा विष्णव इदन्न मम मरुतो गणानामधिपतयस्ते मावन्त्वस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा मरुद्भ्य इदन्न मम पितरः पितामहाः परे वरे ततास्ततामः इहमावतस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहोत्यागस्वाहा पितृभ्य इदन्न मम मन्त्रोक्तदेवताभ्य इदन्न मम अप उपस्पृश्य ऋताषाढृतधामाग्निर्गन्धर्वस्तस्यौषधयोऽप्सरस ऊर्जो नाम स इदं ब्रह्म क्षत्रं पातुता इदं ब्रह्म क्षत्रं पान्तु तस्मै स्वाहा अग्नये गन्धर्वाय इदन्न मम ताभ्यः स्वाहा ओषधीभ्योऽप्सरोभ्य इदन्न मम सगुंहितो विश्वसामा सूर्यो गन्धर्वस्तस्य मरीचयोऽप्सरस आयुवो नाम स इदं ब्रह्म क्षत्रं पातुता इदं ब्रह्म क्षत्रं पान्तु तस्मै स्वाहा सूर्याय गन्धर्वाय इदन्न मम ताभ्यः स्वाहा मरीचिभ्योऽप्सरोभ्य इदन्न मम सुषुम्नः सूर्यरश्मिश्चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसो बेकुरयो नाम स इदं ब्रह्म क्षत्रं पातुता इदं ब्रह्म क्षत्रं पान्तु तस्मै स्वाहा चन्द्रमसे गन्धर्वाय इदन्न मम ताभ्यः स्वाहा नक्षत्रेभ्योऽप्सरोभ्य इदन्न मम भुज्यस्व पर्णो यज्ञो गन्धर्वस्तस्य दक्षिणा अप्सरसस्तवा नाम स इदं ब्रह्म क्षत्रं पातुता इदं ब्रह्म क्षत्रं पान्तु तस्मै स्वाहा यज्ञाय गन्धर्वाय इदन्न मम ताभ्यः स्वाहा दक्षिणाभ्योऽप्सरोभ्य इदन्न मम प्रजापतिर्विश्वकर्मा मनो गन्धर्वस्तस्य सामान्यप्सरसो वह्नयो नाम स इदं ब्रह्म क्षत्रं पातुता इदं ब्रह्म क्षत्रं
तु तस्मै स्वाहा मनसे गन्धर्वाग इदन्न मम ताभ्य स्वाहा ऋक्सामेभ्योऽप्सरोभ्य इदन्न मम इशिरो विश्वव्यचावातो गन्धर्वस्तस्यापोऽप्सरसो मुदानामस इदं ब्रह्म क्षत्रं पातुता इदं ब्रह्म क्षत्रं पान्तु तस्मै स्वाहा वाताय गन्धर्वाग इदन्न मम ताभ्य स्वाहा अभ्योऽप्सरोभ्य इदन्न मम भुवनस्य पते यस्य त उपरि गृहा इह च स नो रास्वाज्यानिगुं रागस्पोषकुं सुवीर्यगुं संवत्सरीणागस्वस्तिग् स्वाहा भुवनस्य पत्ये इदन्न मम परमेष्ठ्यधिपतिर्मृत्युर्गन्धर्वस्तस्य विश्वमप्सरसो भुवो नाम स इदं ब्रह्म क्षत्रं पातुता इदं ब्रह्म क्षत्रं पान्तु तस्मै स्वाहा मृत्यवे गन्धर्वाग इदन्न मम ताभ्य स्वाहा विश्वस्माप्सरोभ्य इदन्न मम सुक्षितिः सुभूतिर्भद्रकृत् सुवर्वान् पर्जन्यो गन्धर्वस्तस्य विद्युतोऽप्सरसो रुचो नाम स इदं ब्रह्म क्षत्रं पातुता इदं ब्रह्म क्षत्रं पातु तस्मै स्वाहा पर्जन्याय गन्धर्वाग इदन्न मम ताभ्य स्वाहा विद्युद्भ्योऽप्सरोभ्य इदन्न मम दूरे हेतिरमृडयो मृत्युर्गन्धर्वस्तस्य प्रजा अप्सरसो भीरुवो नाम स इदं ब्रह्म क्षत्रं पातुता इदं ब्रह्म क्षत्रं पान्तु तस्मै स्वाहा मृत्यवे गन्धर्वाग इदन्न मम ताभ्य स्वाहा प्रजाभ्योऽप्सरोभ्य इदन्न मम चारुः कृपणकाशीकामो गन्धर्वस्तस्याधयोऽप्सरसः शोचकन्ते नाम स इदं ब्रह्म क्षत्रं पातुता इदं ब्रह्म क्षत्रं पान्तु तस्मै स्वाहा कामाय गन्धर्वाग इदन्न मम ताभ्य स्वाहा आदिभ्योऽप्सरोभ्य इदन्न मम स नो भुवनस्य पते यस्य त उपरि गृहा इह च उरुब्रह्मणे स्मै क्षत्राय महिषर्म यच्छ स्वाहा भुवनस्य पत्ये ब्रह्मण इदन्न मम प्रजापते नागस्वाहा प्रजापतय इदन्न मम भो स्वाहा अग्नय इदन्न मम भुव स्वाहा वागव इदन्न मम स्तुव स्वाहा सूर्याय इदन्न मम यदस्य कर्मणोत्यरीरिचं यद्वान्यो न विहाकरम् अग्निष्ठस्विष्टकृत् विद्वान् सर्वज्ञस्विष्टकुं सुभृतं करोतु स्वाहा अग्नये स्विष्टकृत इदन्न मम अथ परिध्यञ्जनम् चरुः कर्मसु प्रधानद्रव्याज्येन निधानक्रमात् परिध्यञ्जनं कृत्वा अथ परिधिप्रहरणं परिधीन् प्रहरति मध्यमं परिधिमग्नौ प्रहृत्य अन्यौ परिधिहस्ताभ्यामादाय युगपदग्रौ प्रहरन् उत्तरार्ध्यस्याग्रमङ्गारेषु पोहति Please get ready for Samsrava Homam. Darvidvayena Samsravan Juhote. अथ प्रायश्चित्तहोमः अस्मिन् रुद्रहोमकर्मणि अविज्ञात प्रायश्चित्तादीनि करिष्ये अनाज्ञाते यदाज्ञातं यज्ञस्य क्रियते मिथो अग्ने तदस्य कल्पय त्वगुं हिवेत्थ यथा तथग् स्वाहा अग्नय इदन्न मम पुरुषसम्मितो यज्ञः यज्ञः पुरुषसम्मितः अग्ने तदस्य कल्पय त्वगुं हिवेत्थ यथा तथग् स्वाहा अग्नय इदन्न मम यत्पाकत्र मनसा दीनदक्षाण यज्ञस्य मन्वते मर्तासः अग्निष्ठद्धोता क्रतुविद्विजानन् यजिष्ठो देवागुं मृतशो यजाति स्वाहा अग्नय इदन्न मम अस्मिन् रुद्रहोमकर्मणि मध्ये संभावित समस्त मंत्रलोप क्रियालोप भक्तिलोप श्रद्धालोप नियमलोप निष्ठालोप द्रव्यलोप न्यूनातिरिक्तादि विस्मृति विपर्यास समस्त दोष प्रायश्चित्तार्थं सर्व प्रायश्चित्ताहुतिं होष्यामि
ఓం భూర్భువః స్సువః స్వాహా ప్రజాపతయ ఇదన్న మమ సర్వం శ్రీ విష్ణవే స్వాహా శ్రీ విష్ణవే పరమాత్మన ఇదన్న మమ నమో రుద్రాయ పశుపతయే స్వాహా రుద్రాయ పశుపతయ ఇదన్న మమ అప ఉపస్పృశ్య. ప్లీజ్ గెట్ రెడీ ఫర్ వసోర్ధార. वसोर्धारां ज्योतिवसोर्मेधारा सदिति वा एताहूयते घृतस्य वा एनमेषा धारामुष्मिल्लोके पिन्वमानोपतिष्ठता येन जुहोति तेजो वा आज्यन्ते जोवसो धारा तेजसैवास्मै तेजो वरुन्धे थोका भावैवसो धारा कामानेवा वरुन्धे यं कामयेत प्राणानस्यान्नाद्यं विच्छिन्द्यामिति विग्राहं तस्य जुहुयात् प्राणानेवास्यान्नाद्यं विच्छिनत्ति यं कामयेत प्राणानस्यान्नाद्यगुं सन्तनुयामिति सन्ततात् तस्य जुहुयात् प्राणानेवास्यान्नाद्यगुं सन्तनोति द्वादशानि जुहोति द्वादशमासात् संवत्सरः संवत्सरेणैवास्मा अन्नमवरुन्धेन्नञ्चमे कृत्तम इत्याहैतद्वा अन्नस्य रूपगुं रूपेणैवान्नमवरुन्धेऽग्निश्चमापश्चम इत्याहैषा वा अन्नस्य योनिस्सयो येवान्नमवरुन्धेर्धेन्द्राणि जुहोति देवता एवावरुन्धे यत्सर्वेषामर्थमिन्द्रः प्रति तस्मादिन्द्रो देवतानां भोगिष्टभास्तम इन्द्रमुत्तरमाहेन्द्रियमेव निन्दुपरिष्टां दधाति यज्ञायुधानि जुहोति यज्ञो वै यज्ञायुधानि यज्ञमेवावरुन्धेतो एतद्वै यज्ञस्य रूपगुं रूपेणैव यज्ञमवरुन्धे बभृतश्च मे स्वगाकारश्च म इत्याह स्वगाकृत्या अग्निश्च मे घर्मश्च म इत्याहैतद्वै ब्रह्मवर्चसस्य रूपगुं रूपेणैव ब्रह्मवर्चसमवरुन्धरश्च मे साम च म इत्याहैतद्वै
छन्दसा रूपकं रूपेणैव छन्दागस्य वरुन्धे गर्भाश्च मे वत्साश्च म इत्याहैतद्वै पशूनागुं रूपेणैव पशूनवरुन्धे कल्पान् जुहोत्य क्लुप्तस्य क्लुप्त्यै युग्मदयुजे जुहोति मिथुनद्वायोस्तरावती भवतोऽभिक्रान्त्या एका च मे तिस्रश्च म इत्याह देवछन्दसं वा एका च तिस्रश्च मनुष्यछन्दसं च तस्रश्चाष्टौ च देवछन्दसं चैव मनुष्यछन्दसं चावरुन्धात् त्रयस्त्रिगुं चतो जुहोति त्रयस्त्रिगुं चद्वै देवता एवावरुन्ध अष्टाचत्वारिगुं चतो जुहोत्यष्टाचत्वारिगुं च दक्षरा जगति जागता पशवो जगत्यैवास्मै पशूनवरुन्धे वाजश्च प्रसवश्चेति द्वादशं जुहोति द्वादशमासाः संवत्सर एव प्रतिष्ठते ॐ शान्तिः अग्नाविष्णुभ्याम् इदं नमः Take the Vasordhara to the hall. Offer 1 drop of ghee on the colossus. सामगागन्नास्ते हाम ओहाम ओहाम ओ अहमन्नमहमन्नमहमन्नम् अहमन्नादो ओहमन्नादो ओहमन्नादः अहग्श्लोककृत अहमस्मि प्रथमजा ऋतास्य पूर्वं देवेभ्यो अमृतस्य नाभायि यो मा ददातु स इदेवमा अहमन्नमन्नमदन्तमास्मि अहं विश्वं भुवनमध्यमवां सुवर्णज्योतिः य एवं वेद इत्युपनिषत् Please get ready for Purnahuti. Please get ready for Purnahuti. Om Purnahuti Muttaman Juhoti Sarvam Vai Purnahuti Sarvamevapnoti Atho Iyam Vai Purnahuti Asyameva
प्रतिष्ठते पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ ह्रीं ह्रौं नमः शिवाय सांगाय सायुधाय सपरिवाराय सर्वात्मिकाय सर्वालंकार भूषिताय श्री सांब परमेश्वराय नमः इतः पूर्वं प्राणबुद्धिदेह धर्माधिकारतः जाग्रत् स्वप्न सुषुप्ति अवस्थासु मनसा वाचा कर्मणा हस्ताभ्यां पद्भ्यां उदरेण शिष्णा यत्स्मृतं यदुक्तं यत्कृतं तत्सर्वं ब्रह्मार्पणं भवतु स्वाहा। Get ready for Saptate Agni. Saptate Agni Samidha Sapta Jekva Sapta Rijaya Sapta Dhama Priyani Sapta Hotra Sapta Dhatra Gajanti Sapta Jodhira Pranasva Dhute Dasvaha Agnaye Saptavata Iranna Mama Vaushate Adyasthalim Uttarato Nidhaya अथ प्रायश्चित्त प्राणायामः. Kindly settle down, please. Kindly settle down and perform pranayamam. अथ परिषेचनम् अदितेन्वमग्गस्थाः अनुमतेन्वमग्गस्थाः सरस्वतेन्वमग्गस्थाः देवसवितः प्रासावीः. अथ बलिप्रकरणम् ओम मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधे पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः आदित्यात्मक श्रीरुद्राग इमं बलिं दधामि. अथ प्रणितापात्र उद्वासनम्. Please perform Achamanam after washing hands and face.
अथ प्रणितापात्र उद्वासनम. Have some akshatas in hand. ओम वरुणाय नमः सकलाराधनै स्वर्चितं ततः प्रणितापात्रं स्वपुरत आदाय प्रणिताजलम् आदाय. Add some water to Pranitapatram. सदसि सन्मे भोगा सर्वमसि सर्वं मे भूया पूर्णमसि पूर्णं मे भूया अक्षितमसि मामे श्रेष्ठाः. அடுத்து प्राच्यां दक्ष प्राच्यां दिशि देवा ऋत्विजो मार्जयन्तां दक्षिणायां दिशि मासा पितरो मार्जयन्तां प्रतीच्यां दिशि गृहाः पशवो मार्जयन्ताम् उदीच्यां दिश्याप ओषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्ताम् शेषम् अधो निनीय आत्मानं पत्नीं च प्रोक्ष्य ब्राह्मणेष्वमृतगुं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु माम्. अथ ब्रह्मा उद्वासनं दक्षिणतो निषादितं ब्रह्माणं सम्पूज्य तस्य वरं दत्त्वा ब्रह्मन् वरं ते ददामि ब्रह्मणे नमः सकलाराधनै स्वर्चितम्. अथ परिस्तरण विसर्जनम्. You should take that also. Should take that also. Take that. That's okay. That can stay. कल के लिए फिर चाहिए. ओके. अथ अग्नि उपस्थानम्. स्वाहा इति चिदग्नेरुपस्थानं करिष्ये. अथ आत्मा उद्वासनम्. अग्नेनय सुपथाराये अस्मान् विश्वानि देव भयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठां ते नम उक्तिं विधेम अग्नये नमः इति रुद्राग्निम् आत्मनुद्वासयामि. हृदये अंजलिं दद्यात्. लं पृथिव्यात्मने गंधं कल्पयामि. हम आकाशात्मने पुष्पं कल्पयामि. यं वायुवात्मने धूपं कल्पयामि. रमग्न्यात्मने दीपं कल्पयामि. वम अमृतात्मने अमृतं कल्पयामि. संसर्वात्मने समस्तोपचारान् समर्पयामि. Have some akshatas and darbhas in hands. Tap the edges of the Homakundam. आवाहित श्री सांब परमेश्वर कलशेस्मिन् लिंगेस्मिन् संयोजयामि. From tomorrow, with the Vasordhara, give one of your assistants to go and do the necessary things. Similarly, for offering akshatas, once you have touched the homakundam, give to your assistant who will go inside and offer on the kalashas. Then we can wind up the homam faster. Otherwise, pradhana homakatra going up and down will take some time, correct?
So there is a question as to why Jayadi Homam is performed. Jaya Adi. It's for Indra, for victory. Victory in what? For whatever purpose the Homam was performed, to get victory in that. The purpose of doing Atirudra Homam is Mahaprayashchitta, Mahaprayashchitta Karma. To beg for forgiveness for all the sins done knowingly or unknowingly, not only by us but for everyone in the universe. So, to get victory in that purpose of getting forgiveness from Mahadev, we are doing the Jayadi Homam to get victory for that purpose. So, similarly, depending upon whichever Homam you do, Jayadi Homam is done to get victory for that purpose. So, it's not only for materialistic purposes. For spiritual purposes also you need victory. And that is what we are doing, which is far more noble. And it is not only for us, it's for the entire universe. And that too we are doing on the banks of Ganga. Ganga is already pure. This Bhumi is already pure. And on top of that, just bathing in Ganga removes all sins. And then we are doing Atirudram here on the banks of the Ganga. If this is not a blessing because of Purva Janma Sukritam or whatever good we have done or our forefathers have done in the previous Janma, that is a punyam we are getting now to be able to do this. Look at the location. That is a sure sign that whatever spiritual endeavor we have set out to will be successful. There are some indications you can see just from that. So we'll now do the Prarthana. Mahadevanji will read out the Prarthana. इदमिष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्य पागुं सुरे अथ प्रार्थना नमस्ते गार्हपत्याय नमस्ते दक्षिणाग्नये नम आहवनीयाय महावेद्यै नमो नमः कान्तद्वयोपपाद्याय कर्मब्रह्मस्वरूपिणे स्वर्गापवर्गरूपाय यज्ञेशाय नमो नमः यज्ञेशाच्युत गोविन्द माधवानन्तकेशव कृष्ण विष्णो हृषीकेश वासुदेव नमोऽस्तु ते मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुताशन यद्धुतं तु मया देव परिपूर्णं तदस्तु ते प्रागाश्चित्तान्यशेषाणि तपः कर्मात्मकानि वै यानि तेषामशेषाणां कृष्णानुस्मरणं परं श्रीकृष्ण कृष्ण कृष्ण अथ अभिवादये नमस्कारः अथ भस्मरक्षा After collecting Bhasma Raksha, please have your assistant go and apply it on the kalashams and you do Kayena Vacha Samarpanam. ॐ बृहत्सामक्षत्रभृद्वृद्धवृष्णियं दृष्टुभौजशुभितमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सकरेण रक्ष त्रयायुषं जमदग्नेः कश्यपस्य त्र्यायुषं यद्देवानां त्र्यायुषं तन्नो अस्तु त्र्यायुषं शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसेः अथ समर्पणं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि ॐ तत्सत् हर हर महादेव
हर हर महादेव, हर हर महादेव, हर हर महादेव। जय चंडी, जय चंडी, जय चंडी। Namaskaram. Now Trisupara Mandam will be recited. After that, those who want to go for lunch can go for lunch. Rest who are doing Sandhya Vandanam will assemble as usual in front of Gangaji to perform Sandhya Vandanam. Trisuparna Mantram will now be recited by Mahadevanji. At the same time, the assistants, I wouldn't say only the assistant, all the team members should cooperate to clean up the Homakundam and get it ready for next day's Homam. This is a good opportunity for you to understand what is Patra Sadhanam, what is Shatpatra Prayogam, what is Praktoyam, what is Brahma, what is Pranita Patram, what is Prokshani Patram, what is Itara Darvi, what is Pradhana Darvi, Ajya Patram. Get everything ready for the next day. This is how you learn. Homam is not learned by just jumping and starting to do Homam for first day. Learning the mantra, observing, serving, chanting, and then you will be ready, because then the actions will flow nicely because you have watched and absorbed. All of you have received a wonderful opportunity to observe. Don't relax. This is a learning process. Thank you so much. Now Mahadevanji will recite Trisuparna Mantram. ॐ ब्रह्ममेतु मां मधुमेतु मां ब्रह्ममेव मधुमेतु मां यास्ते सोम प्रजावत्सोभिसो अहं दुष्स्वप्नहं दुरुषः यास्ते सोम प्राणागस्ताञ्जुहोमि त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् ब्रह्महत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति असहस्रात् पङ्क्तिं पुनन्ति ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अद्यानो देवसवितः प्रजावत्सावे सौभगं परादुष्वप्नियगुं सुव विश्वानि देवसवितर्दुरितानि परासुव यद्भद्रं तन्मासुव मधुवाता ऋतायते मधुक्षरं तिसिन्धवः माध्वेर्नः सन्तोषधेः मधुनक्तमुतोषसि मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमाल्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः य इमं त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् भ्रूणहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति असहस्रात् पङ्क्तिं पुनन्ति ॐ ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मदेवानां पदवेः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृध्राणागस्वधितिर्वनानागुं सोमः पवित्रमत्येतिरे भन्ने अगुंसः शुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिथिर्दुरो नसते दृषद्वरसदृतसद्व्योमसदब्जा गोजा ऋतजा अद्रिजा ऋतं बृहत् ऋचेत्वा रुचेत्वा समित्स्रवन्ति सरितो नधेनाः अन्तर्हृदा मनसा पोक्यमानाः घृतस्य धारा अभिचाकशीमि हिरण्ययो वेतसो मध्य आसां
तस्मिन् सुवर्णो मधुकृत्कुलाये भजन्नास्ते मधुदेवताभ्यः तस्या स ते हरगः सप्ततीरे स्वधां दुहाना अमृतस्य धारा य इदं त्रिसुपर्णमगाचितं ब्राह्मणाय दद्यात् वीरहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ ॐ शान्ति शान्ति शान्तिः